वेङ्कटेशाय शेषाद्रिनिलयाय च। ॐ नमो वेङ्कटेशाय शेषाद्रिनिलयाय च। वृषदृग्गोचरायाथ विष्णवे सततं नमः। सदञ्जनगिरीशाय वृषाद्रिपतये नमः। मेरुपुत्रगिरीशाय सरस्वामितटीजुषे। कुमाराकल्पसेव्याय वज्रदृग्विषयाय च। सुवर्चलासुतन्यस्तसैनापत्यभराय च। रामाय पद्मनाभाय सदा वायुस्तुताय च। त्यक्तवैकुण्ठलोकाय गिरिकुञ्जविहारिणे। हरिचन्दनगोत्रेन्द्रस्वामिने सततं नमः। शङ्खराजन्यनेत्राब्जविषयाय नमो नमः। वसुपरिचरत्रात्रे कृष्णाय सततं नमः। अब्धिकन्यापरिष्वक्तवक्षसे वेङ्कटाय च। सनकादिमहायोगिपूजिताय नमो नमः। देवजित्प्रमुखानन्तदैत्यसङ्घप्रणाशिने। श्वेतद्वीपवसन्मुक्तपूजिताङ्घ्रियुगाय च। शेषपर्वतरूपत्वप्रकाशनपराय च। सानुस्थापिततार्क्ष्याय तार्क्ष्याचलनिवासिने। मायागूढविमानाय गरुडस्कन्धवासिने। अनन्तशिरसे नित्यमनन्ताक्षाय ते नमः। अनन्तचरणायाथ श्रीशैलनिलयाय च। दामोदराय ते नित्यं नीलमेघनिभाय च। ब्रह्मादिदेव दुर्दर्श विश्वरूपाय ते नमः। वैकुण्ठागतसद्धेम विमानान्तर्गताय च। अगस्त्याभ्यर्थिताशेषजनदृग्गोचराय च। वासुदेवाय हरये तीर्थपञ्चकवासिने। वामदेवप्रियायाथ जनकेष्टप्रदाय च। मार्कण्डेय महातीर्थजातपुण्यप्रदाय च। वाक्पतिब्रह्मदात्रे च चन्द्रलावण्यदायिने।